नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नागेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां वृषवाहनाभ्यां विरुचि विष्णुन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्याम्। अनघं जनकं जगतां प्रथमं वरदं करशूलधरं सुलभं करुणाम्बुनिधिं कलुषापहरं प्रणमामि महेश्वरमेकमहम्। अमलं कमलोद्भवगीतगुणं शमदं समदासुरनाशकरम् रमणीयरुचिं कमनीयतनुम् नमः साम्ब शिवं नतपापहरम्। शिवं शङ्करं बन्धुरं सुन्दरेशं नटेशं गणेशं गिरीशं महेशं दिनेशेन्दुनेत्रं सुगात्रं मृडानी पतिं श्रीगिरीशं हृदा भावयामि। भृङ्गीच्छानटनोत्कटः करिमदग्राही स्फुरन्माधवाह्लादो नादयुतो महासितवपुः पञ्चेषु नाचादृतः सत्पक्षः सुमनो वनेषु स्वपुनः साक्षान्मदीये मनोराजीवे भ्रमराधिपो विहरतां श्रीशैलवासी विभुः। सोमोत्तंसः सुरपरिषदां येष जीवातुरीशः पाशच्छेत्ता पदयुगजुषां फुल्लमल्लीनिकाशः ध्येयो देवः प्रकटितवधूरूपवामात्मभागः श्रीशैलाग्रे कलितवसतिर्विश्वरक्षाधुरीणः। येणं पाणौ शिरसि तरुणोल्लासमेणाङ्कखण्डम् पार्श्वे वामे वपुषि तरुणीं दृक्षुकारुण्यलीला भूतिं फाले स्मितमपि मुखे गाङ्गमम्भः कपर्दे बिभ्रत्प्रेम्णा भुवनमखिलं श्रीगिरीशः सपायात्। श्रीशैले स्वर्णशृङ्गे मणिगणरचिते कल्पवृक्षाळिशीते स्फीते सौवर्णरत्नस्फुरितनवगृहे दिव्यपीठे शुभार्हे आसीनः सोमचूडः सकरुणनयनः साङ्गनस्मेरवक्त्रः शम्भुः श्रीभ्रामरीशः प्रकटितविभवो देवता सार्वभौमः। या योगिवृन्दहृदयाम्बुजराजहंसी मन्दस्मितास्तुतमुखी मधुकैटभग्नी विघ्नान्धकारतटभेदपटीयसी सा मूर्तिः करोतु कुतुकं भ्रमराम्बिकायाः। कस्तूरीतिलकाञ्चितेन्दुविलसत्प्रोद्भासि फालस्थली कर्पूरद्रवमिश्रचूर्णकपुरामोदोल्लसद्वीटिका
लोलापाङ्गतरङ्गितैरधिकृपासारैर्सदानन्दिनी श्रीशैलस्थलवासिनी भगवती श्रीमातरं भावये। राजन्मत्तमराळमन्दगमनां राजीवभद्रेक्षणां राजीवप्रभवादिदेवमकुटै राजत्पदाम्भोरुहां राजीवायतपत्रमण्डितकुचां राजाधिराजेश्वरी श्रीशैलस्थलवासिनी भगवती श्रीमातरं भावये। श्रीनाथादृतपालितत्रिभुवनां श्रीचक्रसञ्चारिणी गानासक्तमनोज्ञयौवनलसद्गन्धर्वकन्यादृताम् दीनानामतिवेलभाग्यजननीं दिव्याम्बरालङ्कृताम् श्रीशैलस्थलवासिनी भगवती श्रीमातरं भावये। उभौ दर्वीकुम्भौ मणिकनकसम्भावितगुणौ दधानापाणिभ्याम् अमृतरसमृष्टान्नकलितौ कडाढ्य कल्याणि कलितसदन श्रीगिरिशिरसि असौ भ्रामर्यम्बा रचयतु मदिष्टार्थविभवम्। వస్తా చంద్ర. ఎర్లీగా వాళ్ళ ఫేస్ తో వాళ్ళు బాల్ మూవ్ చేయటం అలాంటి ఏమన్నా ట్రబుల్ క్రియేట్ చేస్తారని నాకు అనిపిస్తుంది.